This conference will now be recorded. तेन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानसम्भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये द्वितीयः पादः। वैष्णवी कल्याणिका वदामि महोदय। अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये द्वितीयः पादः। अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये द्वितीयः पादः। धान्यानां भवने क्षेत्रे धान्यानां भवने क्षेत्रे खन् धान्यानां भवने क्षेत्रे खन् व्रीहिशाल्योर्ढक् यवयवकषष्टिकाद्यत् विभाषातिलमाशो मा भङ्गाणुभ्यः सर्वचर्मणः कृतः खखञौ यथा मुखसम्मुखस्य दर्शनः खः तत्सर्वादेः पथ्यङ्गकर्मपत्रपात्रं व्याप्नोति आप्रपदं प्राप्नोति अनुपद सर्वान्नायानयं बद्धा भक्षयति नेयेषु परोवरपरं अवारपारात्यन्तानुकामङ्गामि समां समां विजायते अद्यश्वीनावष्टब्धे आगवीनः अनुग्वलङ्गामि अध्वनो यत्खौ अभ्यमित्राच्छ गोष्ठात् खञ् भूतपूर्वे अश्वस्यैकाः गमः शालीनकौपीने अधृष्टाकार्ययोः व्रातेन जीवति साप्तपदीनं सख्यं हय्यङ्गवीनं संज्ञायां तस्य पाकमूले पील्वादिकर्णादिभ्यः कुणब्जाहचौ पक्षात्तिः पक्षात्तिः
पक्षात्तिः तेन वित्तश्चुञ्चुप्चणपौ तेन वित्तश्चुञ्चुप्चणपौ तेन वित्तश्चुञ्चुप्चणपौ विनैभ्यान्नानान्यौनसः विनङ्भ्यां नानान्यौनसः विनङ्भ्यां नानान्यौनसः वेश्शालच्छङ्कटचौ वेश्यालच्छङ्कटचौ वेश्यालच्छङ्कटचौ सम्प्रोदश्च कटच् सम्प्रोदश्च कटच् सम्प्रोदश्च कटच् अवात्कुटारच्च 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 न ते नासिकायाः संज्ञायां टीटैनाटज्भ्रटचः न ते नासिकायाः संज्ञायां टीटङ्नाटज्भ्रटचः न ते नासिकायाः संज्ञायां टीटङ्नाटज्भ्रटचः नेर्बिडज्बिरीसचौ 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 इनच् पिटच्चिकचिच इनच्पिटच्चिकचिच इनट् इनच्पिटच् इनट् इनच्पिटच्चि इनच्पिटच्चिकचिच इनच्पिटच्चिकचिच पुनः इनच्पिटच्चिकचिच इनच्पिटच्चिच इनच्पिटच्चिकचिच इनच्पिटच्चिकचिच उपाधिभ्यान्त्यकन्नासन्नारूढयोः उपाधिभ्यां त्यकन्नासन्नारूढयोः कर्मणि घटोठच् कर्मणि घटोठच् तदस्य सञ्जातं तारकादिभ्य इतच् तदस्य सञ्जातं तारकादिभ्य इतच् तदस्य सञ्जातं तारकादिभ्य इतच् प्रमाणे द्वयसद्दग्धन्मात्रचः प्रमाणे द्वयसज्दग्धन्मात्रचः प्रमाणे द्वयसज्दग्धन्मात्रचः पुरुषहस्तिभ्यामण् च पुरुषहस्तिभ्यामण् च पुरुषहस्तिभ्यामण् च यत्तदेतेभ्यः परिमाणे वतु यत्तदेतेभ्यः परिमाणे वतु यत्तदेतेभ्यः परिमाणे वतु किमिदं भ्यां वोघः किमिदं भ्यां वोघः किमिदं भ्यां वोघः किमः सङ्ख्यापरिमाणेडति च किमः सङ्ख्यापरिमाणेडति च किमः सङ्ख्यापरिमाणेडति च धन्यवादः विहान् कः अस्ति राम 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 भगिनी तृतीयाध्यायस्य द्वितीयः पादः 61 to 80 वदामि आम् वदतु स्वद्विषद्रोहदोहयुजविदभिदच्छिदजिनीराज उपसर्गे विद्विखजोन्मिः छन्दसि सहः वहश्च कव्यपुरीश पुरीशे शून्यट हव्येनन्तः पेदं जनसनखनप्रमगमो विट अधो निन्ने क्रव्ये च दुहः कक्षश्च मन्त्रेष्वेतवहो शस्त्र पुरोढाशोऽन्विन्न पुनः वदतु मन्त्रेष्वेतवहो पुरोढाशोऽन्विन्न अवेयजः विजुपेच्छन्दसि आपोमनिन् क्वनिपश्च अन्येभ्योऽपि दृश्यन्ते क्वच स्थः कच सुप्यजातो निनिस्ताच्छील्ये तत्सद्युपमाने व्रते धन्यवादाः मम भ्राता अपि वदति वदतु अहं 71 तः वदामि मन्त्रेष्वेतवहोक्षस्पुरोडाशोऽन्विन् अवेयजः विजुपेच्छन्दसि आदो मनिन् क्वनिपश्च अन्येभ्योऽपि दृश्यन्ते क्वच स्थः कच सुप्यजातौ निनिस्ताच्छील्ये कर्तर्युपमाने व्रते बहुलमाभीक्ष्णे मनः आत्ममाने खच्च भूते करणे यजः कर्मणि हनः ब्रह्मभ्रूणवृत्रे शुकृत बहुलं छन्दसि सुकर्म पापमन्त्रपुण्य शुक्रयः सोमे सुयः अग्नौ चेः कर्मण्यज्ञाख्यायां
कर्मणि निविक्रियः दृशे क्वनिप् कर्मणि निर्विक्रियः कर्मणि निविक्रियः कर्मणि निर्विक्रियः दृशे क्वनिप् राजनियधिक्रियः सहे च सप्तम्यां जनेर्डः पञ्चम्यामजातौ उपसर्गे च संज्ञायाम् अनौ कर्मणि। धन्यवादः। सम्यक् उक्तं, धन्यवादः। सुधा भगिनी महोदय वदतु। सर्वयोर्दारिसहोः सर्वकूलाभ्रकरीषेषु कषः मेघर्ति भयेषु कृञः क्षेमप्रियमद्रेञ्च आशिते भुवः करणभावयोः संज्ञायां भृतृवृजिधारिसहितपिदमः गमश्च अन्तात्यन्ताध्वदूरपारः सर्वानन्तेषु डहः आशिशिहनः दहः नास्ति, अन्तात्यन्ताध्वदूरपार सर्वानन्तेषु डः। अन्तात्यन्ताध्वदूरपारः सर्वानन्तेषु डः दूरपार सर्वानन्तेषु, दूरपार इत्यनन्तरं सकारद्वयं नास्ति, एकः एव सकारः। अन्तात्यन्ताध्वदूरपार सर्वानन्तेषु डः। अन्तात्यन्ताध्वदूरपार सर्वानन्तेषु डः अन्तात्यन्ताध्वदूरपार सर्वानन्तेषु डः आशिशिहनः अपे क्लेशतमसोः कुमारशीर्षयोर्निनिः लक्षणे जायापत्योष्टक् अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनी आढ्यः सुभगस्थूलपलित नग्नान्धप्रियेषु च्वर्थेष्वच्वौ कृञकरणेख्युन् कर्तरि भुवः खिष्णुखुकञौ स्पृशोनुदके क्विन् ऋत्विग्दधृक्स्रग्दिग् पुष्णिगञ्चुयुजिकृञ्चाञ्च त्यदादिषु दृशो नालोचने कञ्च सत्सु द्विषद्रुहदुहयुज विदभिद छिद्द जिनीराजामुपसर्गेऽपि क्विप् भजोन्विः छन्दसि सह भजोन्विः नकारः न श्रूयते। भजोन्विः छन्दसि सह वहश्च कव्यपुरीशपुरीष्ये शून्युट् हव्येनन्तः पादं क्रमगमो विट् अदो नन्ने जनसनखन क्रमगमो विट् अदो नन्ने क्रव्ये च दुह कब्घश्च मन्त्रे श्वेतवहोक्थशस्पुरोडशोन्विन् अवेयजः मन्त्रे श्वेतवहोक्थशस्पुरोडाशोन्विन् अवेयजः विजुपे छन्दसि आतो मनिन् क्वनिपश्च अन्येभ्योऽपि दृश्यन्ते क्विच्च स्थः कच सुप्यजातो निनिस्ताच्छील्ये कर्तर्युपमाने व्रते बहुलमाभीक्ष्ण्ये मनः आत्ममाने खश्च भूते करणे यजः कर्मणि हनः ब्रह्म भ्रूणवृत्रेषु क्विप् बहुलं छन्दसि सुकर्म पापमन्त्र पुण्येषु क्रियः सोमे सुन्यः अग्नौ चेः कर्मण्यज्ञाख्यायां कर्मणि निर्विक्रियः दृशे क्वनिप् राजनियुधिक्रियः सहे च सप्तम्याञ्जनेर्डः पञ्चम्यामजातौ उपसर्गे च संज्ञायाम् अनौ कर्मणि अन्येष्वपि दृश्यते निष्ठा। तावदेव। धन्यवादः। सम्यक्। वेङ्कटेश्वरन् गोपाल पर्याः कः अस्ति? नमस्ते मैडम। 61 to 121 I will. Madam. So तत्सोद्विषद्रुहदुहयुत विदच्छिद विनीराजामुपसर्गेऽपि क्वप भजोन्भिः छन्दसि सह वहश्च कव्यपुरीशपुरीष्येषु न्युट हव्येनन्तः पादं जनसनखन क्रमगमो विट् अदो नन्ने जनसनखन क्रमगमो विट् अदो
अदो नन्ने द्रव्ये च दुहकवचश्च दुहकघश्च दुहकभ्यश्च गश्च मन्त्रे श्वेतवहोक्त शस्पुरोडाशोन्मिन् अवेयजः विजुपे छन्दसि आतो मणिपश्च अन्येभ्योऽपि दृश्यन्ते क्विच्च स्थख च सुप्यजातौ निनिस्ताच्चील्ये कर्तयुपमाने व्रते बहुलमाभीक्ष्णे मनः आत्ममाने कश्च भूते करणे यजः कर्मणि हनः ब्रह्मभ्रूण वृत्रेषु क्विप् बहुलं छन्दसि सुकर्म पाप मंत्र पुण्येषु क्रियः सोमे युतः अग्नौ चे अग्नौ चे कर्मण्य Can you please repeat 90th sutra? 90 सोमे सुयः अग्नौ चेः कर्मण्यज्ञयाख्यायां कर्मण्यज्ञाख्यायां कर्मणि निर्विक्रियः दृशे वनिप् राजनि युधि क्रियः सहे च सप्तभ्यां जनेर्डः पंचम्यामजातौ उपसर्गे च संज्ञायाम् अनौ कर्मणि अन्येष्वपि दृश्यते निष्ठा सुयजोनिप् दीयते रतृन् छन्दसि लिट् लिटः कानज्वा क्वसुश्च भाषायां सदवस श्रुवः उपेयिवाननाश्वाननं चानश्च लुङ् अनध्यतने लङ् अभिज्ञावचने वृट् न यदि विभाषा सकाङ्क्षे विभाक्षा साकाङ्क्षे परोक्षे लिट् हशश्वतोर्लङ् च प्रश्ने च सन्नकाले लक्ष्मे अपरोक्षे च ननौ पृष्ठ प्रतिवचने नन्वोर्विभाषा तावदेव। धन्यवाद। विजया हेतिराजन् भगिनी, विजया भगिनी अस्ति वा? सुमति सुब्रह्मण्यं का अस्ति? नमस्ते महोदय। श्रूयते महोदय? श्रूयते। आदितः वक्ष्यामि। कियत् पर्यन्तं? यावत् स्मर्यते तावत्। अभ्यासः तु न कृतम्, एवमेव समयः अस्ति इति धिया। अभ्यासं कृत्वा वदति चेत् वदतु। किन्तु प्रयत्नं तु करिष्ये महोदय, कृपया वदामि तर्हि। कर्मण्यण क्वावामश्च आतोनुपसर्गेकः सुपस्थः तुन्दशोकयो परिमृजापनुदोः प्रेदाज्ञः समीक्षः गापोष्ठक हरतेरनुद्यमने च वयसि च आङिताच्छील्ये अर्हः स्तम्भकर्णयोरमिजपोः समिधातो संज्ञायाम् अधिकरणे शेतेः चरेष्ठः भिक्षासेनादायेषु च पुरोग्रतोऽग्रेष सर्तेः पूर्वे कर्तरि क्रियो हेतुताच्छील्यानुलोम्येषु दिवा विभानिशा प्रभा भास्करान्तानन्तादि बहुनान्ति किं लिपि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाह्वहर्य तद्धनुररुषु कर्म निभृतौ न शब्द श्लोक कलह गाथा वैरचाटु सूत्र मंत्र पदेषु स्तंभश कृतोरिं हरते धृतिनाथयो पशो हरतेर्धृतिनाथयो पशो हरतेर्धृतिनाथयो पशो फले गृहिरात्मं हरतेर्धृतिनाथयो पशो हरतेर्धृतिनाथयो पशो
फले गृहिरात्मं भरिश्च छन्दसि वनसनरक्षिमताम् ये जेखश नासिकास्थनयोध्माधेटोः नासिकास्तनयोर्ध्माधेटु महाप्राणः नास्ति। नासिकास्तनयोर्ध्माधेटोः नासिकास्तनयोध्माधेटोः नाडीमुष्ट्योश्च उदिकूले रुजिवहोः वहाब्रेलिहः परिमाणे पचः मितनखे च विद्धुर्षोस्तुदः असूर्यललाटयो दृशितपोः उग्रं ललाटयोर्दृशितपोः असूर्यललाटयोर्दृशितपोः उग्रं पश्ये पाणिन्धमाश्च रेफः न श्रूयते। असूर्यललाटयोर्दृशितपोः इत्यत्र विसर्गः अस्ति यश्च रेफः भवति, एवञ्च तत्र रेफस्य श्रवणं न भवति। ललाटयोर्दृशितपोः असूर्यललाटयोर्दृशितपोः असूर्यललाटयोर्दृशितपोः ललाटयोर्दृशितपोः असूर्यललाटयोर्दृशितपोः उग्रं पश्येरम्मदपाणिन्धमाश्च प्रियवशे वदखच द्विषत्परयोस्त्वापेः वाचियमो व्रते द्विषत्परयोस्तापेः स्वापेः नास्ति द्विषत्परयोस्तापेः वाचियमो व्रते सर्वयोर्दारिसहोः सर्वकुलाभ्रकरीषेषु कषः मेघर्ति भयेषु क्रियः क्षेमप्रियमद्रेञ्च आशिते भुवः कर्णभावयोः संज्ञायां भृतृवृजिधारि सहितपि दमः गमश्च अन्ताद्यन्ताद्वदूरपार सर्वाणन्ते षुडः आशिषिहणः अपि अन्ताद्यन्ताद्वदूरपार अन्त अत्यन्त अन्तात्यन्ताध्व दकारः श्रूयते अन्ताद्यन्ताध्वदूरपार सर्वानन्ते षुडः आशिषिहणः अपे क्लेशतमसोः कुमारशीर्षयोर्निनिः लक्षणे जायापत्योष्ठक अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिणि आढ्यसुभगस्थूलपलितनग्नान्त प्रियेषु च्वर्तेष्वच्वौ प्रियकरणेक्षिण् कर्तरि भुवक्षिष्णुखुकयो स्पृशोनुदके क्विन् ऋत्विग्दधृक्स्रग्दिगुष्णिग अंचु युजि कृञ्चाञ्च ऋत्विग्दधृक्स्रग्दिग उष्णिग अंचु युजि कृञ्चाञ्च त्यदादिशु दृशो नालोचने कैञ्च सत्सु द्विष द्रुह दुह युज विदभिदच्छिदजिनी राजामुपसर्गेऽपि क्विप भजोन्मिः छन्दसि सहः वहश्च कव्यपुरीशपुरीष्येषुण्युट हव्येनन्तपादं जनसनखनक्रमगमो विट अदो नन्ये क्रव्ये च दुहकब्घश्च मन्त्रे श्वेतवहोक्थशस्पुरोडाशोन्विन् अवे यजः विजुपे छन्दसि आतो मनिन् क्वणिवनिपश्च अन्येष्वोऽपि दृश्यन्ते अन्येभ्योऽपि दृश्यन्ते क्विप्च स्थक्क च सुप्यजातौ निणस्ताच्छील्ये कर्तरि उपमाने व्रते बहुलमाभीक्ष्णे मनः आत्ममाने खश्च भूते करणे यजः कर्मणि हनः ब्रह्म भ्रूणवृत्रेषु क्विप बहुलं छन्दसि सुकर्म पाप मंत्र पुण्येषु क्रियः सोमे सुयः अग्नौ चेः कर्मण्यज्ञाख्यायां कर्मणि निविक्रियः दृशे कर्मणि निर्विक्रियः दृशे क्वणिप राजनियुधिक्रियः सहे च सप्तम्यां जनेडः पंचम्याम जातो उपसर्गे च संज्ञायाम् अणौ कर्मणि अन्येष्वपि दृश्यते निष्ठा सुयजोर्मणिप जीर्यते ऋतृण छन्दसि लिट लिटक्कानज्वा क्वसश्च भाषायां सदवसश्रुवः पेयिवाननाश्वाननूचानश्च लुङ् अनद्यत नीलम् अभिज्ञावच निर्लिट न यदि विभाषा साकांक्षे परोक्षे लिट हशश्वतो लङ् च प्रश्ने चासन्न काले लक्ष्मे अपरोक्षे च ननो पृष्ठ प्रतिवचने नन्वोर्विभाषा पुरिलुङ् चास्मे लटशत्रुशान चाव प्रथमा समानाधिकरणे पुरिलुङ् चास्मे वर्तमाने लट लटशत्रुशान चाव प्रथमा समानाधिकरणे संबोधने च लक्षण हेत्वो क्रियायाः तौ सत पुंयजो शानन इंधार्यो शत्रुकृच्छ्निनि
द्विषो मित्रे ताच्छील्यवयोवचनशक्तिषु चानश पुण्यजो शानन ताच्छील्य वयो वचन शक्तिषु चानच चानश इंग धार्यो शत्रकृच्छ्रेणी द्विषो मित्रे सिंहो यज्ञ संयोगे अर्ह प्रशंसायाम् आक्वे तच्छील तद्धर्म तत्साधुकारिषु तच्छील आक्वे तच्छील तद्धर्म तत्साधुकारिषु तृन् अलङ्क्रेण निराक्रेण प्रजनोत्पचोत्मत अलङ्क्रे निराक्रेण प्रजनोत्पचोत् पचोत्पतोन्मदरुच्य पत्रपवृतु वृद्धु सहचरैष्णु च न्येच्छन्दसि भुवश्च ग्लाजिस्थश्चक्स्नुः स्त्रसि गृधि दृशि क्षिपेक्नुः समितिष्टाभ्यो घिनुण सम्प्रचानुरुधान्यमान्य स परिसृ संसृज परिदेवि संज्वर परिक्षिप परिरट परिवद परिदह परिमुह दुष द्विष द्रुह दुह युजा क्रीड विविचत्यज रज भजाति चरापचरामुषाभ्याहनश्च पौकशलशकत्थस्रम्भः अपेच लशः वे प्रेलपसृद्रुमथवदवसः निन्दहिंसक्लिशखाद विनाश परिक्षिप परिरट परिवादि व्याभाष सूयोवि देवी कृशोश्चोपसर्गे चरणशब्दार्थाद कर्मकाद्युच अनुदाते तश्च हलादेः चङ्क्रम्य दन्द्रम्य श्रीगृधि ज्वलशुचलशपतपदः कृदमण्डार्थेभ्यश्च नयः सूददीपदीक्षश्च लशपतपदस्था भूवृषकनहमगम श्रुभ्य उकै जल्पवृक्ष लशपतपदस्था भूवृषहनकमगम श्रुभ्य उकै जल्पभिक्षकुट्टलुण्टवृङ्गशाकन प्रजोरिणिः चिदृक्षि विश्रेन्वमाव्यथाभ्यम परिभूप्रसूभ्यश्च स्पृहि गृहि पति तयि निद्रा तन्द्रा श्रद्धाभ्य आलुच दाध्ये श्री सदसदोरुः सृघस्य दाध्ये श्री सदसदोरुः सृघस्य मरच भंज भासमिदो घुरच विधि भिदिच्छिदे कुरच इन्नस्ति सर्तिभ्यः क्वरप गत्वरश्च जागरूकः यज जपदशायङः नमि कंपि स्म्यजसकमहिंसदीपोरः सना संशभिक्षौः बिन्दुरिच्छुः क्याच्छन्दसि आदृगमहन जनकिकिनौ लिच्च स्वपितृशोर्णजिन श्रुवन्द्योरारुः भ्यक्कृक्लुकनौ स्तेष भास पिसकसो वरच यश्च यङः भ्राज भास दुर्विद्युतोर्जिप्रुजुग्रावस्तु वक्विप अन्येष्वपि दृश्यते अन्येभ्योऽपि दृश्यते भुवसंज्ञान्तरयोः विप्रसंव्योढ्वसंज्ञायां धक्कर्मनिष्ठन् दाम्नीशस युयुजस्तुतुदसिसि च मिह पतदशनः करणे हलसूकरयो पुवः अर्तिलूधूषु खनसहचर इत्रः भुवसंज्ञायां कर्तरि चर्षि देवतयोः नीतक्तः मतिबुद्धिपूजार्थेभ्यश्च कर्मणि दिवापू सर्वसत्सु बहुलमन्येष्वपि नन्वोषमिति भञ्ज भासद कर्मण्यष्टौ कण्ठस्थीकरणं कृतं वा भगिनि? महोदय किं कण्ठस्थीकरणं कृतं वा अथवा पारायणं कृतं? उभयमपि प्रायशः कण्ठस्थितिः किञ्चित् मध्ये पारायणम् सम्यक् उक्तं, परन्तु क्वचित् भवत्या शकार सकार नकार नकारयोः नाम समानम् उच्चारणं क्रियते। तदेव अहं भवते प्रेषयिष्यामि किं मम रेकार्डिङ्ग् यथार्थः कः? अहं from 100 sutra 120 no sorry 90 sutra 110 sutra. Okay, you can start. सोमे सुयः अग्नौ चेः कर्मण्यज्ञाख्यायां कर्मणि निर्विक्रियः सहे च दृशे क्वनि राजनियुधिक्रियः सहे च सप्तम्यां जनेर्डः पंचम्यां जातो उपसर्गे च संज्ञायाम् अनौ कर्मणि अन्येष्वपि दृश्यते निष्ठा सुयजोऽन्वनिप् जीर्यते रतृन छन्दसि लिटः कानज्वा वसुश्च भाषायां सदवसश्रुवः उपेयवाननाश्वाननूचानश्च लुङ् अनद्यतने लङ् धन्यवादः। रूपसुधा भगिनी। नमस्ते भगिनी। आं नमस्ते। वदामि वा? आं, तस्मात् वदति सूत्रसङ्ख्या 41 to 80.
41 to 80. आरम्भं करोतु। पू सर्वयोर्दारि सहोः सर्वकूलाभ्रकरीशेषु कषः मेघर्ति भयेषु प्रियः क्षेम प्रियमद्रेञ्च आशिते भुवः करणभावयोः संज्ञायां भृतृवृजिदारि सहितपि दमः गमश्च अन्ताद्यन्तादधूरपार सर्वानन्तेषु डः आशिषिहनः अन्ताद्यन्ताद्दूरपार सर्वानन्ते मैडम अन्तात्यन्ताध्व द्य इति श्रूयते अन्ताद्यन्ताद्दूरपार सर्वानन्तेषु डक आशिषिहनः अपे क्लेशतमसोः कुमारशीर्षयोर्निनिः दक्षिणे जायापत्योष्ठक अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पानिघताडघौ शिल्पिनि आढ्य सुभग स्थूल पलित नग्नान्ध प्रियेषु च्व्यक्तेष्वच्चो प्रियः करणेक्तुं कर्तरि भुवः विष्णुष्कृकञौ दृश स्पृशोनुदके क्विप् ऋत्विग् दधृक् स्नग्दिग्वृष्णिगञ्च युजि कृञ्चाञ्च यदादिषु दृशोनालोचने कञ्च सस्सुदृशद्रुह दुह युज विद भिदच्छिद जिनीराजामुपसर्गे पिक्विप् भजोन्विः छन्दसि सहः वहश्च कव्यपुरीश पुरीशेषु न्युट् हव्येनन्तः पादम् अधोनन्ने कव्ये च दुःखश्च कव्येनन्तः पादम् जनसनखन क्रमगमो विट् अधो नन्ने क्रव्ये च दुःखभ्यश्च मन्त्रे श्वेतवपुक्तशस्पुरोडाशोन्विन् अवेयजः विजुपे छन्दसि आतो मणिं पनिपश्च अन्येभ्योऽपि दृश्यन्ते क्विप् च च सुप्यजातौ निनिस्ताच्छील्ये कर्तर्युपमाने व्रते बहुलमाभिष्ण्ये यत धन्यवादः तावत् पर्यन्तम् श्रूयते वा भगिनि? धन्यवादः। विजया अस्मि। विजया हेतिराजन् अस्मि। श्रूयते वा भगिनि? आं श्रूयते। भवती श्वः वक्तुं शक्नोति वा? धन्यवादः भगिनि, अहं वदामि। अत्र समापयामः। तेनाक्षरसमाम्नानि अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनिये